पञ्चानां सर्वं पापं विदहति। ॐ मा देवो शान्ति अन्तरिक्षगुं शान्ति पृथिवी शान्तिरापा शान्तिरौषधया शान्ति वनस्पतया शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि सुख शान्ति। हरि ओं मा देवो शान्ति अन्तरिक्षगुं शान्ति पृथिवी शान्तिरापा शान्तिरौषधया शान्ति वनस्पतया शान्ति विश्वे देवा शान्ति ब्रह्म शान्ति सर्वगुं शान्ति चतुर्थो विश्वतो मुखो विश्वतो विश्वस्पाशापादं सम्पत्रे द्यावा एका आवाहनं न जानामि न जानामि त्वर्चनं पूजास्य न जानामि क्षम्यतां परमेश्वर। यदक्षरं पदभ्रष्टं मात्राय वेदस्सर्वक्षम्यतां देवी प्रसीद परमेश्वरी पापोऽहं पापकर्माहं पापात्मा पापसम्भवात्रायं पुण्डरीकाक्ष सर्वपापहरो हरि। मन्त्रेण क्रियायेण भक्तिहीनं सुरेश्वरी यत् पूजितं मया देवी परिपूर्णं तदस्तु मे। नमो वय पुण्डरीकाक्षं नरसिंहं दैत्यशोधनं श्रीकेशं जगन्नाथं वागेशं वरदायकं सर्वगुणादिगुणातीतं जानकीवल्लभं। हरि ओम्। अच्युतं केशवं श्रीरामनारायणं कृष्णदामोदरं।